श्रीपादवल्लभ गुरु प्रत्यूषः समजायत शय्यां विहाय भगवन् समाज्ञापय दैनिकम्। उत्तिष्ठोत्तिष्ठ श्रीपाद श्रीवल्लभ जगत्पते धर्मरक्षार्थमुत्तिष्ठ सर्वलोक नमस्कृता। श्रीपूतसुमती देवी गर्भशुक्तिमुक्ता फला राजते पूर्वसन्ध्येयं प्रबुद्धस्व महागुरो। वृक्षाग्रनीडनिलयाश्च खगाळिवर्गाः श्रुत्युत्सवं कृतवतो मधुरैस्वरैश्च। मन्दं प्रवाति पवनः सुमगन्धमेत्या श्रीपादवल्लभ गुरो तव सुप्रभातम्। प्राप्तः प्रभातसमयोऽन्धतमः प्रयातम् प्राचीमुखेरुणरुचा सवितुः प्रकाशः दीप्यते। गलितकान्तिमुपैति चन्द्रः श्रीपादवल्लभ विभो तव सुप्रभातम्। पुष्पासवं फलरसं वितरन्ति वृक्षाः पद्माकरेषु विकसन्ति च पद्मषण्डाः। गोपाङ्गणेषु दधिमन्थन घोषास्ते श्रीपादवल्लभ गुरो तव सुप्रभातम्। गोदावरी विमलवारिषु गाहनेन पूता द्विजाश्रुतिचयांश्च पठन्त्युषस्सु। तादृक्स्वरानुकरणेन रुवन्ति कीराः श्रीपादवल्लभ गुरो तव सुप्रभातम्। नक्तं नभस्यतितरां तव दिव्यकान्तेः अन्वेषणे च नितरामनवाप्तकामाः। ताराविधुर्गलितकान्तियुताः प्रभाते श्रीपादवल्लभ गुरो तव सुप्रभातम्। नक्तं जलाशयसुमेषु मधुरताः स्वश्रेयोर्धिनस्तव पदाश्रय काङ्क्षया च। तप्त्वा तपः फलमवाप्य परं प्रहृष्टाः गायन्ति सुस्वररवं तव सुप्रभातम्। व्याप्ता दिवाकरकराहि समन्ततश्च गच्छन्ति पाल्यपशवश्चरणाय वन्याम्। तेषां गळेषु निनदः खलु घण्टिकानाम्। कर्णोत्सवं वितनुते तव सुप्रभातम्। पापापनोदनपरायण पूर्वसन्ध्या भावत्कदीयसुमुखोज्ज्वल कान्तिपूर्णा। देदीप्यते अखिल जगत्प्रतिबोधनाय श्रीपादवल्लभ गुरो तव सुप्रभातम्। आरामपूगमहिरुच्छद पुष्पवर्गात् उद्गम्य रुच्य मधुदिव्यसुगन्धवर्गाः। जिह्वाञ्चनासिकपुटं परितोषयन्ति श्रीपादवल्लभ गुरो तव सुप्रभातम्। स्वामिन् समाश्रित समाज रुजापनोदा
दीक्षासुबद्धकरकङ्कण सत्यशीला श्रीपीठिकापुरनिवास सुचारुरूपा श्रीपादवल्लभ गुरो तव सुप्रभातम्। त्वन्नाम मन्त्र पठने परिशक्तचित्तम् देवाधिपम् तव हि दिव्यपदाब्ज भक्तम् सम्भावनाय परिबोधयितुम् च शक्रम् प्रोत्तिष्ठ वल्लभ विभो तव सुप्रभातम्। अज्ञानपूरित जगत्परिबोधनाय मानुष्य भावमुपगम्य समागतोऽसि पुल्लाब्जनेत्र जनसेवित पादयुग्मा श्रीपादवल्लभ गुरो तव सुप्रभातम्। कालत्रयस्य विपरीतकृतौ समर्थ संसारिणां सकलदुःखनिवारणाच्च सौख्यावह प्रयतने च निबद्ध भावा श्रीपादवल्लभ गुरो तव सुप्रभातम्। आचार्य भक्त पितृदेव सुछात्रवर्गाः सन्देह विस्मययुताः किल त्वामपृच्छन् तेभ्यः प्रदर्शितमहो तव दिव्यतत्त्वम् श्रीपादवल्लभ गुरो तव सुप्रभातम्। श्रीस्मर्तृगामि गुरुदत्त महानुभाव दिव्यावतार शिवशक्ति समन्वितोऽसि भूलोक संकट विनाशक दिव्यमूर्ते श्रीपादवल्लभ गुरो तव सुप्रभातम्। श्रीदत्तदेव शरणागतिबोधनाय भक्ताळि निर्मल मनः परितर्पणाय दिव्यावतारमुपगम्य भुवं प्रविष्टः श्रीपादवल्लभ गुरो तव सुप्रभातम्। हिंसा प्रवृत्तिमय हेय गुणावलिप्तम् दुर्वृत्तपूर्ण कलिकाल मनुष्य जातम् सन्मार्गदर्शन पुरस्सर रक्षणाय च आगम्य बोधितवतस्तव सुप्रभातम्। गोदावरी घनतरङ्ग मृदङ्गवाद्यैः वीणासुनाद कलितैश्च सुवेणुनादैः गायन्त्यनन्तचरितम् तव भक्तवृन्दाः श्रीपादवल्लभ गुरो तव सुप्रभातम्। सूर्येन्दुभुज बुधवाक्पति शुक्रसौरि स्वर्भानुकेतु परिषत्तव दर्शनार्थम् आगत्य सेवनरता तव मन्दिराग्रे वासं करोति भवता तव सुप्रभातम्। भोगो सुवर्णगृहधान्यधनाधिनाथा भक्त्या समस्तविभवान् भवतः सकाशे विन्यस्य तावकपदापचितिं विधातुम् सक्ता भवन्ति भवता तव सुप्रभातम्। श्रीरामानन्दवर्यैः
विवृतविविधमोक्षेषु सायुज्ययुक्ताः ये तेषां दर्शनस्पर्शन विभवयुताः सद्गतिं प्राप्नुवन्ति। तत्कारुण्य प्रभावः खलु भवति भवत्सत्यसङ्कल्पभावात् दत्तात्रेयावतारा प्रभुवरा जगति भाग्यसम्पत्प्रदातः। दिव्यरत्नमणीन्द्र दिव्यरुचिरालङ्कार संशोभितः लोकातीत धगद्धगायित महत्तेजो विराजत्वपुः भक्तानामभयप्रदो भवभयप्रध्वंसनोद्भासितः तं वन्दे च महौजसं सकरुणं श्रीवल्लभं देशिकम्। त्रैविध्यात्मक शक्तिरूप भवतः कीर्तिः परा दृश्यते चैतन्य प्रकृतिद्वयात्मक भवद्भ्रात्रो समुद्धारणम् वर्षाष्टद्वयप्राय एव पुरतो निर्गम्य सन्न्यासनं च अज्ञानप्रकृतिं विहाय भवतो ब्रह्मत्वसन्दर्शनम्। श्रीवल्लभेन्द्र तव दिव्यमहत्त्वशक्तिः किं वर्ण्यते कुटिलमान्त्रिकदुष्टकृत्यम् भङ्गीकृतं करुणया रमणीनृसिंहपाणिग्रहं च विनिवर्त्य सुखं प्रदिष्टम्। कल्याणप्रदपूर्णचन्द्रवदनम् भक्तामृतापादकम् कारुण्याम्बुधिमग्नलोकविततिम् शक्रादिभिः संस्तुतम् चैतन्यप्रदम् अक्षयाक्षरपदम् भृङ्गारुपीठोज्ज्वलम् भद्रं भद्रवरप्रदम् विजयिनं श्रीवल्लभं संश्रये। श्रीयोगिराट् मुनिवरात्रिवरप्रदातः शैवावधूतविलयानलक्लेदकारिन् श्रीयोगिवल्लभविलोल जगन्नियन्तः सिद्धेश्वर प्रथमदेशिक ज्ञानसिन्धो संस्कारहीन शिवरूप दिगम्बरेशा मायाविमुक्त जटिवर्य जगज्जटीन्द्र श्रीदेवदेव कमलेक्षण दत्तदेवा श्रीपादवल्लभ गुरो परिपालयास्मान्। प्रायः 16 वर्ष एव भवतः कालत्रये पर्यये क्षान्तिक्रान्तिविभूतिवैभवयुताः त्वद्भक्तवृन्दास्तदा हे श्रीवल्लभ वर्गवर्णरहितं नैर्मल्यभावं दिशन् दत्तात्रेयमहावतारविभवम् लोके तनोषि प्रभो। श्रीविष्णुनाभिकमलं हिमशैलजातं माहेश्वरार्चन विधावुपयुक्तपद्मम् एतानि धातृकमलानि विकासवन्ति तैः
पूजितस्त्वमसि सौम्यवरः प्रसन्नः। आत्मानात्मविचारपर्वणि च लोकाचारचर्चाविधौ धर्माधर्मविचक्षणे च वनिता पावित्र्यनिर्धारणे विद्वद्भिः सह वादसङ्गतिविधौ प्रामाण्यसंदर्शने प्रत्यक्षं तव वाक्पटुत्वगरिमा वर्ण्यातिशायी प्रभो। यन्नामश्रवणेन्द्रियप्रियकरम् यत्स्पर्शनं सौख्यदम् यद्रूपं खलु नेत्रपर्वममलं निर्माल्य गन्धः पुनः। घ्राणामोदकरो हि कीर्तनविधिर्जिह्वाफलं देहिनाम् तच्छ्रीवल्लभदेवपादयुगलं यास्याम भक्त्या सदा। हे दत्तवल्लभ हरेरवताररूप त्वद्दिव्यकान्तिविसरं बहुरत्नकान्तिः सौरिप्रकाश अथवा बडवाग्नितेजः स्याद्वेति शङ्कितवतः किल देववृन्दाः। ताराप्रभानभसि सौरिमयूखकान्तिः भूमौ सुमेरुगिरि मङ्गलपीतवर्णः प्रत्यागताः परिचितिस्तव दिव्यकान्त्या सम्प्रार्थयन्ति भगवन् महिमा विचित्रः। त्वद्दिव्यकान्तिविभवेन नभो हि धूम्रः तारास्फुलिङ्गलघुताम् अनलः कृशश्च तारापधे दिननिशा प्रवरौ गताभौ नैयं गतो गिरिवरः कनकाद्रिवर्यः। श्रीवल्लभोऽवतु समस्तजगत्प्रजालिम् श्रीवल्लभं हि शरणं करवाम भक्त्या श्रीवल्लभेन निहताश्च समस्तपापाः श्रीवल्लभाय च नमांसि शतानि कुर्मः। श्रीवल्लभात् जगदिदं स्थिरतां प्रयाति श्रीवल्लभस्य हि वयं खलु दासदासाः श्रीवल्लभे वसति लोक अयं समस्तः श्रीवल्लभेन्द्र कृपया परिपालयास्मान्। श्रीदेवदेव करुणाकर सत्यशीला योगीश मान्त्रिक कुबुद्धिविनाशकारिन् सर्वज्ञ सर्वदिविज प्रतिरूपदेव श्रीवल्लभेन्द्र भगवन् शरणं व्रजामः। बाधा महाहि गरल प्रविभञ्जकौ च संसार घोर कलिमर्दन शक्तियुक्तौ प्राप्यौ प्रपन्न हृदयैश्च सदा प्रपत्या श्रीवल्लभेन्द्र चरणौ शरणं व्रजामः।
मल्लीजपा सरसिजात शिरीषपुष्पैः सौगन्धिकौषधिदलैः कृतमालिकाभिः सद्भक्तचित्तनिचयै परिसेव्यमानौ श्रीवल्लभेन्द्रचरणौ शरणं व्रजामः। श्रीवल्लभेन्द्र मुनिलोकहृदब्ज भृङ्ग संसारमग्न जनतारक सच्चरित्र मायावितुष्ट जननाशक कामपाल श्रीवल्लभेन्द्र चरणौ शरणं व्रजामः। शश्वत्प्रसन्नवदनाम्बुज दिव्यकीर्ते औदार्यपूर्ण पवनानल दिव्यशक्ते शान्तस्वरूप नियमान्वित संयमीन्द्र श्रीपादवल्लभ विभो शरणं व्रजामः। पापापनोद दलितोद्धर पुण्यशीला पाहि प्रफुल्ल कमलायत दिव्यनेत्र गोदावरी विमलवारि कृताभिषेक श्रीवल्लभेन्द्र चरणौ शरणं व्रजामः। प्रातः प्रपन्न जगती जन पूज्यमानम् भक्तानुकूलवरदं भयनाशकं च आखण्डलादिसुरसेव्यमनन्तशक्तिम् श्रीपादवल्लभ विभो शरणं व्रजामः। यस्मात् समस्त भुवनं भवति प्रसन्नम् यस्माद् विनाशमुपयान्ति भयानुतापाः यस्माच्च भूतनिवः विलयं न यान्ति तं वल्लभं शरणतां हि व्रजाम नित्यम्। श्रीपादवल्लभ गुरो भवतोऽवताराः अष्टद्वयात्मकतया च प्रसिद्धभूताः तैश्च प्रभूतमहिमा जनमोक्षमार्गः सौलभ्यतामुपगत शरणं व्रजामः। भक्तावनाय सुलभाश्रित पारिजात हे लोकदेशिक दयारसपूर्ण चन्द्र श्रीपार्वतीश्वर समातृत सुप्रकाश श्रीपादवल्लभ विभो शरणं व्रजामः। शम्भुश्च केशव इति द्विविधो न देवः अद्वैतमेव न हि तत्र विचारणैव इत्येकहस्तरुहमेव समुन्नमय्य राज्ञे प्रबोधितवतं शरणं व्रजामः। श्रीपादवल्लभ इति प्रथितोऽहमम्ब सर्वा स्त्रियस्तु सुमती सममातृदेव्यः अन्तः स्थितात्मनि पवित्र दृढाभिसन्धिः इत्युक्तवाक्यसरणिं शरणं व्रजामः। श्रीवल्लभाय देवाय मङ्गलाय तमूर्तये मङ्गलानां निवासाय दत्तात्रेयाय मङ्गलम्
अवधूतस्वरूपाय सृष्टिसङ्कल्पशक्तये परब्रह्मस्वरूपाय वल्लभायास्तु मङ्गलम्। स्त्रीत्वसम्भाविनां पुंस्त्वं स्त्रीत्वं पुरुषभाविनां प्रदर्श्यानन्दतत्त्वं हि दर्शितायास्तु मङ्गलम्। सृष्ट्यां कणे कणे त्वं भोः प्रजानां पितरौ भवान् दयातरङ्गितः हृदे दत्तात्रेयाय मङ्गलम्। देवता यक्षगन्धर्वाः योगिनो अदृश्यशक्तयः त्वद्दर्शनाय निरताः तुभ्यं वल्लभमङ्गलम्। ब्रह्माण्डान्तर्निवासाय सर्वतेजस्वरूपिणे श्रीमङ्कराय देवाय वल्लभायास्तु मङ्गलम्। योगविज्ञाननिधये विश्वकर्त्रे हिताय च नारायणस्वरूपाय दत्तात्रेयाय मङ्गलम्। दयातरङ्गिणी धारा शीतलायस्य दृष्टयः विश्वान्तरालव्यापिन्यः तस्मै पूज्याय मङ्गलम्। धर्मसंस्थापनार्थाय कलिगर्वनिवारिणे भक्ताभयप्रदात्रे च दत्तात्रेयाय मङ्गलम्। हृदि वात्सल्यपूर्णाय क्षेमदायकमूर्तये सौन्दर्यपरिपूर्णाय वल्लभायास्तु मङ्गलम्। मङ्गलाशासनपरैः शङ्करार्य पुरोगमैः सर्वैश्च विद्यारण्याद्यैः सत्कृतायास्तु मङ्गलम्। श्रीपाद श्रीवल्लभः शरणं भवतु। लोकाः समस्ताः सुखिनो भवन्तु। श्रीपाद श्रीवल्लभः शरणं भवतु। लोकाः समस्ताः सुखिनो भवन्तु। श्रीपाद श्रीवल्लभः शरणं भवतु। लोकाः समस्ताः सुखिनो भवन्तु।